नमोस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोस्तु रुद्रेन्द्रयमानिलेभ्यः नमोस्तु चन्द्रार्कमरुद्गणेभ्यः। जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः। दासोऽहं कौशलेन्द्रस्य रामस्य क्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं। जयन्ती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। अद्य अस्मिन् व्याख्यानकर्मणि समुपस्थिताः सर्वेपि मनीषिणः विद्वत्तल्लजाः पारम्परिकशास्त्रसंरक्षणतत्पराः अस्माकं सर्वेषां शुभचिन्तकाः अस्मिन् आमुखपटले सन्नद्धाः सर्वेपि श्रद्धासम्पन्नाः गभीराः विद्वांसः। अहं सर्वप्रथमं सर्वान् नमस्करोमि, सर्वान् अभिनन्दामि। एवञ्च यत् यं संकल्पमहं कृतवान् पारम्परिकशास्त्रसंरक्षणस्य तस्मिन् पवित्रतमे पुण्यतमे संकल्पे अहं भवतां पुरतः भवतां साहाय्येन भवतां सततप्रयासेन अहम् अत्र समुपस्थितोऽस्मि। पौनः पुण्येन सर्वेषां स्वागतम् अहं व्याहरामि। भवन्तः सर्वे विदां कुर्वन्त्येव यत् लघुशब्देन्दुशेखरं नागेशभट्टस्य अत्यन्तं तावत् गूढतमा कृतिः, अत्यन्तं रहस्यमयी तप युक्ता च इयं कृतिः, तपः संयुक्ता च इयं कृतिः। अतः नागेशभट्टस्य यद् वैदुष्यं तत्सर्वं वैदुष्यम् अस्मिन् ग्रन्थे वर्तते। अतएव अमुं ग्रन्थम् आधारीकृत्य यदा व्याख्यानं वयं कुर्मः तदा अत्यन्तं मन्मनः तावत् प्रसन्नं भवति। यतो हि केनचित् आचार्येण अत्यन्तं वैदुष्यम् अर्जयित्वा अत्यन्तं तपः प्रसाद्य निर्माणम् आचार्येण कृतं। ये वास्तविक रूपेण यदि शेखरग्रन्थः व्याकरणशास्त्रे न स्यात् तर्हि यादृशं वैदुष्यं प्राप्तव्यमस्माभिः विद्वद्भिः तादृशस्य वैदुष्यस्य प्राप्तिः न स्यात्। अतः भवन्तः सर्वेपि विद्वांसः भवेयुः, आचारसम्पन्नाः भवेयुः, सदाचारिणः भवेयुः, श्रद्धालवः भवेयुः। एवञ्च सर्वं परित्यज्य अस्मिन् आमुखपटले 7 सर्वेपि सन्नद्धाः भवेयुः इति पौनः पुण्येन वारं वारम् अहं सर्वान् प्रार्थयामि। यतो हि इदानीं महान् कालः अयं समागतः यस्मिन् काले काश्यां विशेषतः काश्यां शास्त्रचर्चा अस्माभिः अनुष्ठीयते। तस्यां शास्त्रचर्चायां भवन्तः सर्वेपि मह्यं समयं दत्त्वा अत्र समायान्ति इति अस्माकं सौभाग्यं। यतो हि काश्याम् अध्ययनकाले एव एतावन्तं संकल्पम् अहं गृहीतवान्। भगवता विश्वनाथेन मह्यं यद् उत्तरदायित्वं दत्तं पारम्परिकशास्त्रसंरक्षणपूर्वकम् अध्यापनस्वरूपं यत् दायित्वं तस्य दायित्वस्य निर्वहनं सम्यक्तया स्यात्। तत्र निर्वहने सर्वेषां शुभचिन्तकानां सन्नद्धानां प्रतिभागिनाम् आचार्याणां विदुषां छात्राणां सर्वेषां साहाय्यम् अत्यन्तम् अपेक्षितं।
न केवलं भारतीयानाम् अपितु अन्यदेशीयानामपि विदुषां। यतो हि प्रतिदिनम् अस्माकं शिष्या राधा फ्रांस देशे उषित्वा लघुशब्देन्दुशेखरं सा प्रतिदिनं शृणोति एवञ्च प्रश्नमपि वारं वारं रात्रौ करोति। अस्याः पंक्तेः कः अभिप्रायः, अस्य ग्रन्थस्य कः अभिप्रायः, क्रियाविशेषणं कीदृशं भवति, एतत् सर्वं वारं वारं सा पृच्छति। अतः अत्यन्तं तावद् अत्र काश्यां यत् तपः अस्माभिः सर्वेषां साहाय्येन अनुष्ठीयते तत् तपः भवतां वर्तते। अहं तु भवतां सर्वेषां यथा पूर्वस्मिन् दिने पूर्वस्मिन् काले अध्यापनम् अहं कृतवान् तद्वत् अस्मिन् कालेपि अध्यापनं कर्म अस्माभिः सम्पाद्यते इति भगवता विश्वनाथेन प्रदत्तं यद् दायित्वं तस्य दायित्वस्य निर्वहनम् एव अस्माभिः क्रियते, न किमपि नूतनम् अस्माभिः सम्पाद्यते। गुरुप्राप्तस्य ऋणस्य अपाकरणम् अस्माभिः क्रियते। गुरुभिः यदध्यापितं गुरुभिः यद्दत्तं मह्यं तस्य दत्तस्य तपसः यत् आंशिकं तत्त्वं यथानुभूतं तत्तत्त्वं भवतां पुरतः अहं प्रतिदिनं समर्पये इति पुनः भगवन्तं विश्वनाथं सम्प्रार्थ्य अन्नपूर्णाञ्च प्रणम्य सर्वान् नमस्कृत्य प्रकृतम् अहम् अनुसरामि। भवन्तः सर्वेपि सन्नद्धाः भवेयुः। पूर्वस्मिन् दिने अकथितञ्च सूत्रस्य खण्डनप्रसङ्गे मया शेखरोक्तदिशा व्याख्यानं विहितं। तर्हि खण्डनप्रक्रियायां दुः धातोः अर्थः अस्माभिः सम्पादितः विभागानुकूलव्यापारानुकूलव्यापारः एवञ्च कस्मिन् कर्मणि लकारः आगमिष्यति कर्मवाच्ये गामदोग्धिपयः यदा गो इत्यस्यापि कर्मसंज्ञा पय इत्यस्यापि कर्मसंज्ञा यदा अस्माभिः क्रियते तदा कस्मिन् कर्मणि लकारः स्यात् इत्यत्रापि व्यवस्था अस्माभिः प्रदर्शिता। तत्र मया उक्तं नागेशभट्टेन प्रतिपादितं च यत् अकथितं च सूत्रसत्त्वपक्षे यस्मिन् कर्मणि लकारः आगच्छति तस्मिन्नेव कर्मणि सूत्राभावेपि कर्मवाच्ये लकारः आगमिष्यति। अकथितं च सूत्रसत्त्वे अप्रधानीभूते कर्मणि लकारः आगच्छति मया प्रतिपादितम्। अप्रधानीभूतं कर्म गामिति कथम् अकथितं च सूत्रेण विहित कर्मत्वत्वम् अप्रधानीभूतत्वम् अकथितं च सूत्रसत्त्वपक्षे एकव्यापारार्थकत्वपक्षे अकथितं च सूत्रेण विहितं कर्म गो इत्यस्य अतः गाम इति अप्रधानीभूतं कर्म तस्मिन्नेव कर्मणि लकारः सूत्रसत्त्वपक्षे भवति। यथा एवञ्च सिद्ध्यति गौर्दुह्यते पयः। अकथितं च सूत्राभावे कस्मिन् कर्मणि लकारः भविष्यति इत्यस्मिन् विषये शेखरकारः अत्र कथयति प्रधाने कर्मणि लकारः आगमिष्यति। अकथितं च सूत्रसत्त्वे अप्रधाने कर्मणि लकारः आगच्छति अप्रधानीभूतं कर्म गामिति। अकथितं च सूत्राभावे प्रधाने कर्मणि लकारः आगमिष्यति प्रधानीभूतं कर्म गामिति। अतएव फलैक्ये प्रत्याख्याने न तु फलभेदे सूत्रसत्त्वे यथा गौर्दुह्यते पयः कर्मवाच्ये वाक्यं भवति तदा सूत्राभावेपि गामदोग्धिपयः इत्यत्र कर्तृवाच्यस्य स्थाने यदा कर्मवाच्यप्रयोगः क्रियते तदा गौर्दुह्यते पयः इति रूपं भवति। तत्र प्रधानीभूतं कर्म किम् इति लक्षणं प्रधानीभूतस्य कर्मणः लक्षणं नागेशभट्टेनैव प्रोक्तं नास्माभिः किमपि नूतनं प्रतिपाद्यते। नागेशभट्टेन उक्तं प्रधानीभूतं कर्म किमस्ति यस्मिन् प्रधानीभूते कर्मणि लकारः कर्मवाच्ये स्यात्। यतो हि नागेशः इदानीं कथयति यत् प्रधानीभूतत्वं गवादीनामेव।
गामिति प्रधानीभूतं कर्म तच्च किं कर्म विभागानुकूल व्यापारानुकूल इत्यस्मिन् पक्षे कीदृशं कर्म जत् कर्म प्रधानीभूतं यस्मिन् कर्मणि लकारः आगच्छति तत्र प्रधान कर्मणः स्वरूपं तैः निगदितं यत् कर्तृप्रत्यय समभिभ्यहारी अत्र प्रधानीभूतः यः व्यापारः विभागानुकूल व्यापारानुकूल दुग्धात्वर्थे गोपवृत्तिः यः प्रधानीभूत व्यापारः तस्मिन् प्रधानीभूते व्यापारे साक्षात् विशेषणीभूतं यत् फलं तत्फलाश्रयत्वेन विवक्षितं यत् कर्म तत्कर्म प्रधान कर्म तस्मिन् कर्मणि लकारः आगमिष्यति इति नागेशेन अत्र सिद्धान्तितम्। तर्हि व्यापारद्वयार्थकत्वपक्षे पयनिष्ठ विभागानुकूलः यः व्यापारः तदनुकूलः यः गोपवृत्तिव्यापारः सः व्यापारः प्रधानीभूतः तस्मिन् प्रधानीभूते व्यापारे साक्षात् विशेषणीभूतं फलं किमस्ति गोवृत्तिव्यापारः तादृशव्यापाराश्रयत्वेन व्यापार रूपम यत् फलं तदाश्रयत्वेन विवक्षितं किं कर्म गो इति इत्यस्य गामिति कर्म तस्मिन् गामिति कर्मणि लकारः यदा आगच्छति तदा कर्मणः उक्तत्वात् गो शब्दात् प्रथमा तथा च गौर्दुह्यते पयः इति रूपं सिद्ध्यति सूत्राभावेपि इति नागेशेन अत्र प्रतिपादितम् आसीत्। मया च यथा बुद्ध्या मयापि अस्माकं भवतां पुरतः इदानीं व्यवस्थापितं शेखर अभिप्रायः इदानीं प्रकटितः। अत्र श्रीमद्भिः इदमपि चिन्त्यं पूर्वस्मिन् दिने प्रतिपादितमासीत् प्रधानीभूत कर्म किम् इति मया शेखरोक्तदिशा प्रतिपादितं। पूर्वस्मिन् दिने अध्यापन कर्मणि अस्माकम् अनुजाः अत्र टिप्पण्याम् आसन् अस्माकम् अनुजाः टिप्पण्यां ते के भवन्ति जयपुरस्थाः राष्ट्रीय संस्कृत संस्थाने आचार्य पदे नियुक्ताः अस्माकम् अनुजाः अनुजकल्पा वा यथा स्यात् तथा तैः पृष्टं टिप्पणी च अत्र लिखिता यन्त्रे यत् भवद्भिः कर्म प्रत्यय समभिव्यहारे प्रधानीभूत व्यापारे विशेषणीभूतं यत् फलं साक्षात् तत्फलाश्रयत्वेन विवक्षितं यत् कर्म तत्प्रधानीभूतं कर्म इति भवद्भिः शेखरोक्त दिशा प्रतिपादितम् इति सत्यं तैरुक्तं टिप्पण्यां। पुनश्च तैः आंग्लभाषायां पृष्टं मया उत्तरितं यत् संस्कृतेन वक्तव्यं टिप्पण्यां येन तस्य समुचितम् उत्तरं स्यात्। तैः संस्कृतेनापि लिखितम् अत्र यन्त्रे रात्रौ मया दृष्टं टिप्पणी च दृष्टा अनुजस्य अभिप्रायः अपि अस्माभिः अवगतः। तैरुक्तं सर्वप्रथमं नागेशेन कर्म कर्तृप्रत्यय समभिव्यहारे इति प्रधानीभूतस्य कर्मणः स्वरूपविषये कर्तृप्रत्यय समभिव्यहारे इति नागेशः विशेषणं दत्तवान्। कर्तृप्रत्यय समभिव्यहारे इति विशेषणं कथं दत्तम् एतस्य विवेचनं मया कृतमासीत्। यतो हि कर्मणि प्रत्यये फलस्य प्राधान्यं भवति व्यापारस्य प्राधान्यं न भवति अतः प्रधानीभूते व्यापारे साक्षात् इत्यादि कथनम् असंगतं न स्यात्। तदर्थमेव कर्तृप्रत्यय समभिव्यहारे यत्र यः प्रधानीभूतः व्यापारः तत्र साक्षात् विशेषणीभूतं फलमित्युक्तं। कर्म प्रत्यय समभिव्यहारतस्य वाक्यस्य निराकरणाय किन्तु अस्माकम् अनुजैः अत्र टिप्पणी तावल्लिखिता यत् कर्म प्रत्यय समभिव्यहारे प्रधानस्य कर्मणः स्वरूपं किं भविष्यति। तैरुक्तं विष्णुकांत पांडे महाभागैः यस्य कृते अस्माभिः वक्तुं शक्यते अनुजाय स्वस्ति। यदा अहं सन्यासी संस्कृत महाविद्यालये आसं तस्मिन् काले ते सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य अस्माकं गुरुचरणानां सन्निधौ मिश्रमहाभागानां सन्निधौ
तैः व्याकरणम् अधीतम् अतः ते अस्माकं भ्रातरः कनिष्ठभ्रातरः सन्ति तैरुक्तं कर्म प्रत्यय समभिध्यारे प्रधानीभूतस्य कर्मणः स्वरूपं किं भविष्यति किन्तु इदानीं मनसि यद् आगच्छति केनापि कुत्रापि एवं नोक्तं न वा कैश्चित् अद्यावधि पृष्टं केवलम् अनुजैः एवं भूतः प्रश्नः जिज्ञास्यं वा अत्र तैः उपस्थापितम् इदानीं सर्वेपि विद्वांसः अत्र सन्ति सर्वे पाठयन्ति पाठन कर्मणि प्रायः सर्वे संलग्ना भवन्ति सन्ति अत्र सर्वे इदानीं चिन्तयन्तु कर्म प्रत्यय समभिव्याहारः कुत्र स्थिति कर्म प्रत्यय समभिव्याहारे प्रधानीभूतस्य कर्मणः लक्षण विचारः आवश्यकः नावश्यकः इति सर्वे चिन्तयन्तु अत्र कर्मवाच्यस्य वाक्यं गौर्दुह्यते पया प्रधानीभूतं कर्म कुत्र आसीत् जस्मिन् कर्मणि अयं लकारः आगतः कर्तृप्रत्यय समभिव्याहारे यदा दोग्धित्याकारक कर्तृप्रत्यय समभिव्याहारः आसीत् मन्येऽहम् अद्य न दृश्यते पाण्डे महाभागः टिप्पणी न दृश्यते चित्रमपि न दृश्यते मन्येऽहं क्वचित् व्यस्तः सः तथापि भवन्तः सर्वे शृण्वन्तु कदाचित् ते आगमिष्यन्ति अवश्यं श्रोष्यन्ति यत् कर्म प्रत्यय समभिव्याहारे प्रधानीभूतस्य कर्मवाच्ये प्रधानीभूतस्य कर्मणः स्वरूपं किम् इति तेषां जिज्ञासा आसीत् विचारयन्तु कर्तृप्रत्यय समभिव्याहारे कर्मद्वयं भवति यत्र कुत्रापि कर्तृप्रत्यय समभिव्याहारः गां दोग्धिपयः बलिं याचते वसुधां गर्गान् शतं दण्डयति यत्र कुत्रापि द्विकर्मकाः धातवः सन्ति कर्मद्वये युक्ताः धातवः सन्ति तत्तद् स्थले सर्वत्रापि कर्तृप्रत्यय समभिव्याहारे कर्मद्वयं भवति तर्हि कर्मद्वय मध्ये कस्य कर्मणः प्राधान्यं कस्य अप्राधान्यम् इति विचारः आवश्यकः किन्तु यदि कश्चित् किमपि कर्म उक्तं भवति कश्चित् कर्म पदार्थः उक्तः किमपि कर्म संज्ञकं तत्त्वम् उक्तं तदा उक्ते कर्मणि यदा प्रथमा आगमिष्यति कर्मणि प्रत्यय यदा प्रथमा आगता गौः दुह्यते पयः इति वाक्यं कर्मवाच्ये आगतं तदा अत्र एकमेव कर्म उक्तम इदानीं जातं यः यदुक्तं तत्सर्वथा प्रातिपदिकार्थ संपन्ने च प्रातिपदिकार्थे प्रथमा आगता अतएव गौः अतः यदि एकमेव कर्म इदानीम् अवशिष्टं पयः अत्र पुनः लकारः न तावदपेक्षितः यतोहि लकारस्तु आगतः अतः एकस्मिन् कर्मणि अवशिष्टे एकस्मिन् कर्मणि कस्य प्राधान्यं कस्य अप्राधान्यं मन्येऽहम् एतस्य विचारस्य आवश्यकता नैव मे प्रतिभाति इति भवन्तः अपि मन्ये सर्वेपि तावत् इदानीम् अवगच्छन्ति प्राधान्य अप्राधान्य विचारः तदैव भवितुमर्हति यदा एकं प्रधानम् अपरम् अप्रधानम् आहोषित अनेके पदार्थाः भवन्ति तेषु अनेकेषु पदार्थेषु सत्सु कस्यचित् प्राधान्यं पदार्थस्य कस्यचित् पदार्थस्य अप्राधान्यम् इति विचारः सर्वथा आवश्यकः किन्तु यदा एकम एव तत्त्वं तदा कस्य प्राधान्यं कस्य अप्राधान्यं देवदत्तस्यैव पुत्रः स एव ज्येष्ठः स एव कनिष्ठः यदि गौर्दुह्यते पयः इत्यस्मिन् कर्मवाच्ये एकमेव कर्म इदानीम् अवशिष्टं पयः अपरञ्च यत् अस्ति गौः तत्र तु प्रातिपदिकार्थे प्रथमा उक्तं कर्म वर्तते उक्तस्य कर्मणः उद्भूत कर्मत्व शक्तिमत्वेन प्रतीतिः न भवति यत् कर्म उक्तं भवति तस्य कर्मणः न हि उद्भूत कर्मत्व शक्तिमत्वेन प्रतीतिः यदि उक्तस्यापि कर्मणः उद्भूत शक्तिमत्वेन प्रतीतिः स्यात् तदा द्वितीया तु आगमिष्यत्येव द्वितीया कुत्र आगच्छति उद्भूत कर्मत्व शक्तिमत्वेन
कर्मणि द्वितीया गच्छति किंतु यह यत् कर्म उक्तं चेत् तदा उद्भूत शक्तिमत्वेन कर्मत्वम् इदानीं प्रच्छन्नं वर्तते। किंच उद्भूतं प्रवृत्ति निमित्त तदाश्रय स्वरूप प्रातिपदिकार्थः इदानीम् उद्भूतः कर्मत्वं तावत् अनुद्भूतम् उक्ते कर्मणि। गौरदुह्यते पयः इत्यत्र यत् कर्म गामित्याकारकं यत् कर्म उक्तं चेत् तदा कर्मत्वम् अनुद्भूतं प्रातिपदिकार्थः प्रवृत्ति निमित्त तदाश्रयः नीतोपस्थितो वा इदानीम् उद्भूतः। तर्हि उद्भूत प्रातिपदिकार्थत्वेन एतस्य प्रतीतिः न उद्भूत कर्मत्व शक्तिमत्वेन एतस्य प्रतीतिः। अतः एकम् इदानीं कर्म उद्भूत कर्मत्व शक्तिमत्वेन एकम एव कर्म इदानीम् अवशिष्टं पयः एकस्य कर्मणः अवशिष्टे कस्य प्राधान्यं कर्मवाच्ये एतावान् सर्वोऽपि विचारः मन्येऽहं नागच्छति मनसि विचारस्य आवश्यकतैव न प्रतिभाति इति मे मनसि एतादृशम् उत्तरम् आगतमासीत्। यदा तैः पृष्टम् इदानीं न दृश्यते पांडे महाभागः अस्माभिः मन्येऽहं क्वचित् गतः तथापि यत् मया चिन्तितमासीत् तत्सर्वं भवतां पुरतः मया उपस्थापितम्। इदानीं प्रकृतम् अनुसरामि एतत् पर्यन्तं मया अध्यापितमासीत्। एकं तत्त्वं निवेदयितुम् अहम् इदानीं तावद् प्रयते यत् महाभाष्यकारेण वृद्धिरादैत्यस्मिन् सूत्रे एकं वाक्यम् उक्तम् आसीत्। महाभाष्यकारेण उक्तं गर्गाः शतं दण्ड्यन्ताम्। गर्गान् शतं दण्डयति इति कर्तृवाच्यं, गर्गाः शतं दण्ड्यन्ताम् इति कर्मवाच्यं। तर्हि गर्गाः शतं दण्ड्यन्ताम् इत्यत्र महाभाष्यकारेण उक्तं शतम् इत्यत्र आर्थप्राधान्यं शतस्य, गर्गाणां शाब्दप्राधान्यम्, अतः शाब्दप्राधान्य विशिष्टं यत् कर्म तस्मिन्नेव कर्मणि लकारः आगच्छति। किन्नाम शाब्दप्राधान्यं किन्नाम आर्थप्राधान्यं। तर्हि शाब्दप्राधान्यं नाम शाब्दबोधीय मुख्य विशेष्यत्वम्। शाब्दबोधीय मुख्य विशेष्यत्वं यत्र यस्मिन् वा कस्मिंश्चित् पदार्थे तिष्ठति विशेषता तदा सः पदार्थः शाब्द प्राधान्य विशिष्टः। किंतु यं पदार्थम उद्देश्य यत्किमपि क्रियते तदा उद्देश्यत्वभूतं यत् उद्देश्यत्व विशिष्टं यत् तत्त्वं भवति तत् अर्थ प्राधान्यं भवति। शतम् उद्देश्य इदानीं दण्डस्य विधानं वर्तते। सते तावत् सत्पदार्थे तावत् उद्देश्यत्वरूपम् अर्थ प्राधान्यं वर्तते। यतोहि इदानीं राजा किं कर्तुम् इच्छति, गर्ग समुदायं तावत् दण्डयति। गर्ग समुदायेभ्यः इदानीं शतं गृह्णाति। यदि प्रत्येकं शतस्यैव ग्रहणं तावत् उद्देश्यं स्यात् तदा शतस्य आवृत्तिं कुर्यात्। अतः राज्ञः उद्देश्यं वर्तते यत् समुदायस्य तावद् दण्डदानं स्यात्, समुदायात् शतस्य ग्रहणं स्यात्। अतः शतस्य ग्रहणम् एव राज्ञः उद्देश्यम्। अतः यदि शतस्य ग्रहणं राज्ञः उद्देश्यं तदा उद्देश्यत्वरूपम् अर्थप्राधान्यं सत्पदार्थे, अनुद्देश्यत्वरूपम् अप्राधान्यं गर्ग पदार्थे, तदा कथं गर्गाः इत्यत्र कर्मणि लकारः आगतः इति आशंका वृद्धिरादय सूत्रे भाष्ये आगता वर्तते। किंतु तां शंकां तं भाष्यम् इदानीं समन्वयति नागेशभट्टः। सः कथयति अत्र अर्थप्राधान्यम् अप्राधान्यं कर्मणि लकार विवक्षिते कस्मिन् कर्मणि लकारः स्यात् इति जिज्ञासायाम् अर्थप्राधान्याप्राधान्यं नैव ग्राह्यम् अपितु केवलं शाब्दप्राधान्यं ग्राह्यं। शाब्दप्राधान्ये दण्ड धातुः इत्यस्य अर्थः, दण्ड इत्यस्य अर्थः आदानानुकूल व्यापारानुकूल व्यापारः दण्डी धातोरर्थः।
तरी आदानानुकूल व्यापारानुकूल व्यापार अंतिम व्यापार राज्ञ वर्तते, प्रथम व्यापार गर्गाणाम वर्तते। गर्गस्य प्रथम व्यापार राज्ञ द्वितीय व्यापार। द्वितीय व्यापारे साक्षात् विशेषणीभूतं फलम गर्गवृत्ति व्यापार अतः तत्फलाश्रयत्वेन विवक्षितं किं गर्गेति अतः गर्गस्यैव शाब्द प्राधान्यम अतः तादृशं शाब्द प्राधान्यम गृहीत्वा राजावृत्ति जत प्रधानीभूत व्यापार तस्मिन् व्यापारे शाब्दबोधीय मुख्य विशेषता वर्तते अतः मुख्य प्राधान्यम राजावृत्ति व्यापारस्यैव तस्मिन् व्यापारे साक्षात् विशेषणीभूतं यत् फलं गर्गवृत्ति व्यापारः इदानीं फलं वर्तते तत्फलाश्रयत्वेन विवक्षितं किं गर्ग अतः गर्गस्यैव तावद् इदानीं प्रधानीभूतं कर्म अतः तादृशे प्रधानीभूते कर्मणि लकारः आगच्छति येन गर्गाः शतं दण्ड्यन्ताम् इति रूपं सिद्ध्यति। मन्येऽहं भवद्भिः सर्वैः अवगतम्। अतएव शेखरकारः इदानीं वक्ति सः कथयति गर्गाः शतं दण्ड्यन्ताम् इत्यत्र गर्गाणाम् एव तत्त्वं नाम प्रधानीभूतं कर्मत्वम्। यद्यपि उद्देश्यत्वरूपम अर्थ प्राधान्यं तु सतस्य यतो हि शतम उद्देश्य इदानीं तावद् ग्रहणं क्रियते। राजा इदानीं यत् किमपि गृह्णाति तस्य उद्देश्यं केवलं शतग्रहणमेव। शतग्रहणमेव राज्ञः उद्देश्यं वर्तते अतः शतस्यैव उद्देश्यत्वम् अतः उद्देश्यत्वरूपम अर्थ प्राधान्यं शतस्य अनुद्देश्यत्वरूपम अप्राधान्यं गर्गस्य अतएव न शतावृत्ति अतएव शतस्य आवृत्ति नहीं अपितु समुदायात् शतम गृह्णाति। अतः यदि अर्थ प्राधान्यम कस्मिन् कर्मणि लकारः कर्तव्यः एतस्मिन् विषये अर्थ प्राधान्यस्य ग्रहणं न क्रियते तदा भाष्य विरोधो नास्ति। यदि अर्थ प्राधान्यस्य ग्रहणं क्रियते अस्माभिः तदा शतम इत्यस्मिन् कर्मणि लकारः आगमिष्यति गर्गाः इति न भविष्यति तदा भाष्यं विरुद्धं भविष्यति। तद भाष्यं विरुद्धं न स्यात् अतः अर्थ प्राधान्यं कस्मिन् कर्मणि लकारः कर्तव्यः एवं विचारे इत्यस्मिन् विचारे अर्थ प्राधान्यं परित्याज्यं शाब्द प्राधान्यं च ग्राह्यं शाब्द प्राधान्ये गृहीते यत्र प्रधानीभूतं कर्मिति गर्गिति तस्मिन्नेव कर्मणि लकारः यदि आगतः तदा गर्गा शतं दण्ड्यन्ताम् इति वाक्यं भाष्योक्तं वाक्यम् इदानीं सुसम्पन्नम् अतः न भाष्य विरुद्धं न वृद्धिसूत्रस्य भाष्य विरोधः। एतावत्पर्यन्तं नागेशभट्टेन विचारितं। पुनश्च एकं परस्मैपदानाम् आतुस् अणुल अणल अतुस्थुस् अतुस् अणल्वमाः इत्यस्मिन् सूत्रे एकं भाष्योक्तं वाक्यम् आगतं। तच्च वाक्यं नागेशेन शेखरे इदानीम् उपस्थापितं। भवन्तः तद्वाक्यं शृण्वन्तु। नागेशभट्टेन एकं वाक्यम् अत्र उक्तं। तच्च वाक्यं भाष्यकारेण कुत्र उक्तं परस्मैपदानाम् इत्यस्मिन् सूत्रे उक्तं। भाष्यकृता उक्तम् अहमपि इदम् अनोद्यं नोद्ये सकारमसि त्वन्नोदितः इति वाक्यम् आगतं। भवन्तः वाक्यं शृण्वन्तु विचारयन्तु। परस्मैपदानाम् इत्यस्मिन् सूत्रे वाक्यमस्ति अहमपि इदम् अनोद्यं नोद्ये अहम् अनोद्यं नोद्ये त्वं सकारमसि मया नोदितः मया त्वं सकारम असि नोदितः इति उत्तरं वाक्यं। तर्हि अहमपि इदम् अनोद्यं नोद्ये सकारमसि नोदितः त्वं मया एतादृशं यद् वाक्यम् आगतं तत्र नोदितः अत्र चुद् धातुः नुद् धातुः वर्तते। नुद् धातोः अत्र प्रक्षि पर्यायः अर्थ निबंधना च इयं संज्ञा। अन्यथा सकारम इति एकं कर्मासीत् त्वाम इति एकं कर्मासीत्। अहम त्वाम सकारम नोदितवान् इति कर्तरिवाक्यं। कर्तरिवाक्यं अहम त्वाम सकारम अनोदयत् इति कर्तरिवाक्यम् आसीत्। यदि कर्मवाच्यं क्रियते इदं कर्मवाच्य घटितम् इदं वाक्यं क्रियते तदा मया त्वं सकारं नोदितः कर्मणि अत्ता प्रत्ययः आगतः। तर्हि चुद् धातोः नुद् धातोः पाठः दुहि याच पच दण्ड रुधि प्रक्ष चीब्रू सासजी मथमुसाम इत्यस्मिन्
परिगणिते धातौ नुद धातोः पाठः नास्ति। यदि नुद धातोः पाठः नास्ति तर्हि सकारं त्वम् असि नोदितः मया इति परस्मैपदानाम् इत्यस्मिन् सूत्रे इदं यद् वाक्यं भाष्यकृता उक्तं तस्य भाष्योक्तस्य वाक्यस्य संगतिः कथं भविष्यति। यतो हि यत्र कर्मद्वयमासीत्, एकं त्वाम् अहं त्वां सकारं नोदितवान्, एकं त्वामिति कर्मासीत्, एकं सकारमिति कर्मासीत्। तर्हि कर्मद्वये कस्मिन् कर्मणि यक्ता प्रत्ययः कर्म नोदितः इति कर्मणि यक्ता प्रत्ययः, कस्मिन् कर्मणि यक्ता प्रत्ययः कर्तव्यः इत्यस्मिन् विचारप्रसङ्गे भाष्यकारेण त्वाम् इत्यस्मिन् कर्मणि नोदितः इत्यत्र अक्ता प्रत्ययः नुद धातोः इणिजन्तात् नुद धातोः कृतः, इणिच प्रत्यांत नुद धातोः अक्ता प्रत्ययः कर्मणि कृतः। कस्मिन् कर्मणि? त्वामिति कर्मणि। तर्हि त्वामिति कर्म उक्तं चेत् प्रथमा, यदि प्रथमा तदा त्वामित्यस्य स्थाने प्रथमाया रूपं त्वमिति। कर्तरि इत्यत्र तृतीया आगता अनुक्तत्वात्, अनुक्ते कर्तरि तृतीया। तर्हि अहमित्यस्य स्थाने मया, त्वामित्यस्य स्थाने त्वम्। एवं अनोदयत् इत्यस्य स्थाने कर्मणि भूतकाले यक्ता प्रत्ययः इणिजन्तात् नुद धातोः तदा नोदितः। तर्हि वाक्यम् इदानीम् आगतं भाष्योक्तं मया त्वं सकारं नोदितः असि इति वाक्यमागतं। यदि इदं वाक्यमागतं तदा कथम् अकथितं च सूत्रेण त्वामित्यस्य कर्मसंज्ञा आदौ विचार्यं। यतो हि नुद धातोः इणिजन्तस्य नुद धातोर्वा न द्विकर्मकेषु दुहादि परिगणितेषु धातुषु पाठः। यदि दुहादि परिगणितेषु धातुषु अयं धातुः न पठ्यते तर्हि कथम अकथितं च सूत्रेण अथवा अकथितं च सूत्राभावे कर्तुः सूत्रेण कथम त्वाम इत्यस्य कर्म संज्ञा भविष्यति इति विचार इति प्रश्नः। तथा च नागेशः इदानीं कथयितुमिच्छति यदि नुद धातुः प्रक्षि पर्यायः दुहिया च प्रक्षि ची ब्रू सास जी मथ भुसाम इति परिगणन वाक्ये प्रक्षि धातोः पाठः विद्यते। अतः तत्पर्यायभूतः धातुः नुद धातुः अर्थनिबंधना च इयं संज्ञा न तो स्वरूपाश्रया स्वरूपमाश्रित्य इयं संज्ञा न प्रवर्तते। दुह इति स्वरूपमाश्रित्य ब्रू इति स्वरूपमाश्रित्य न प्रवर्तते। ब्रू धातोः अर्थम आश्रित्य इयं संज्ञा प्रवर्तते अकथितं च सूत्रेण। अतः प्रक्षिति स्वरूपमाश्रित्य न प्रवर्तते। प्रक्षि इत्यस्य अर्थः जिज्ञासा ज्ञापनम्। प्रक्षि धातोः अर्थः कः तदा प्रक्षि धातोः अर्थः इदानीं वर्तते जिज्ञासा ज्ञापनम्। तर्हि जिज्ञासा ज्ञापनम् यदि प्रक्षि धातोः अर्थः द्विकर्मकस्य प्रक्षि धातोः अर्थः जिज्ञासा ज्ञापनम् तर्हि नुद धातोः इणिजन्तस्यापि धातोः अर्थः जिज्ञासा ज्ञापनम्। अतः अर्थः उभयो धातोः अर्थः समानः। समानार्थकत्वेन अर्थनिबन्धना च इयं संज्ञा इति भाष्य प्रामाण्यात्। इदं वार्तिकमपि तत्र आगतम्। एतद् भाष्य प्रामाण्यात् नुद धातोः योगेरपि अकथितं च सूत्रं प्रवर्तते अथवा सूत्राभावे व्यापारद्वयमाश्रित्य कर्मफलद्वयमाश्रित्य कर्तुः सूत्रं च प्रवर्तते इति विचार प्रसंगे इदानीं कस्मिन् कर्मणि लकारः कर्तव्यः। तर्हि नोदितः इत्यस्य अर्थः कः? जिज्ञासा ज्ञापनम्। जिज्ञासा ज्ञापनम् इति अर्थः। नोदितः इत्यत्र कर्मणि यक्ता प्रत्ययः। तथा च किं विषयिणी जिज्ञासा? सकार विषयिणी जिज्ञासा। सकार विषयिणी जिज्ञासा व्यापारः कस्य वर्तते? मया मम अहम यह कर्ता आसीत् तद्वृत्ति व्यापारः। अतः मद्वृत्ति व्यापारजन्या या जिज्ञासा तद विषयिणी जिज्ञासा विषयिणी। किं विषयिणी जिज्ञासा? सकार विषयिणी या जिज्ञासा सकारम असिनोदितः। तर्हि मद्वृत्ति व्यापारजन्य सकार विषयिणी या जिज्ञासा तादृश जिज्ञासा विषयीभूतं जद ज्ञानम तद ज्ञानवान त्वं ज्ञानाश्रयः त्वं। यतो हि ज्ञानमिति
कर्मवाच्ये फलस्यैव प्राधान्यम फल मुख्य विशेषकस्य शाब्दबोधः तर्हि जिज्ञासा ज्ञापनम इत्यत्र सकार विषयिणी या जिज्ञासा तद विषयकम ज्ञानम अत्र नुद धातोः अर्थः तत्र अत्र ज्ञानम यत् फलम वर्तते तस्य फलस्य प्राधान्यम वर्तते यतो हि कर्म स्थले फलस्यैव प्राधान्यम तच्च ज्ञानम कुत्र वर्तते युष्मदर्थे वर्तते युष्मदर्थः कः त्वामासीत् त्वामित्यस्मिन् कर्मणि अक्ता प्रत्ययः जातः स च उक्तः सः कर्म पदार्थः उक्तः उक्ते कर्मणि प्रथमागतः तर्हि त्वामित्यस्य त्वमिति तस्मात् ज्ञानं कुत्र इदानीं वर्तते युष्मदर्थे वर्तते अतएव त्वाम अनोदयति इति कर्तरिवाच्ये ज्ञान रूप फलाश्रयत्वेन त्वामित्यस्य कर्म संज्ञा कर्तुः सूत्रेण सिद्धा आसीत् अतः अत्रापि मदवृत्ति व्यापार जन्य शकार विषयिणी या जिज्ञासा तादृश जिज्ञासा विषयकंच जद ज्ञानम तच्च ज्ञानम युष्मदर्थ त्वदवृत्ति ज्ञानम एवं भूतः यः शाब्दबोधः अयमपि शाब्दबोधः इदानीं संपन्नः प्रधाने कर्मणि इदानीम् अक्ता प्रत्ययः आगतः सकारमिति एकं कर्मासीत् अहं त्वां सकारम अनोदयत इत्यस्मिन् वाक्ये सकारम एकं कर्मासीत् त्वाम एकं कर्मासीत् तर्हि एकं कर्म सकारम जिज्ञासानुकूल ज्ञान जिज्ञासानुकूल व्यापारानुकूल व्यापारः तत्र एकम प्रथम व्यापारः अत्र ज्ञानात्मकः व्यापारः द्वितीय व्यापारः अत्र यः कर्ता वर्तते तद्वृत्ति व्यापारः तस्मिन् व्यापारे प्रधानीभूते व्यापारे साक्षात् विशेषणीभूतं फलं ज्ञानं तत्फलाश्रयत्वेन विवक्षितं त्वामिति अतः तत्कर्म प्रधानीभूतं कर्म तस्मिन् प्रधानीभूते कर्मणि इदानीं लकारः आगतः यदि लकारः आगतः तदा रूपं वाक्यम् इदानीं सिद्धं सकारं त्वं मया नोदिता अतः मदवृत्ति व्यापार जन्य सकार विषयिणी या जिज्ञासा तद विषयकम त्वदवृत्ति ज्ञानम एवं भूतः शाब्दबोधः संपन्नः भाष्यं च संगतम यदि प्रधानीभूते कर्मणि लकारः अस्माभिः नागेशोक्त कर्मणः प्राधान्य लक्षणं गृहीत्वा यदि प्रधानीभूते कर्मणि लकारः अस्माभिः क्रियते तदा भाष्यम् इदानीं सुसंगतं भवति अतएव नागेश भट्टेन उक्तम अहम नागेश भट्टस्य ग्रंथम पठामि तस्य नागेशोक्तस्य ग्रंथस्य व्याख्यानं मया सम्प्रति कृतम् इदानीं वाक्यं पठामि भवन्तः शृण्वन्तु नागेशः कथयति एवमेव सकारम असि नोदितः इति उपपत्तिः सकारम असि नोदितः त्वम् इति वाक्यस्य उपपत्तिः एवमेव इत्यस्य अर्थः प्रधाने कर्मणि अक्ता प्रत्ययः लकारो वा आगच्छति इति स्वीकारे प्रधानीभूतं यत् कर्म कर्तृप्रत्यय समभिभ्यारे त्वां तस्मिन् कर्मणि अक्ता प्रत्ययः नोदितः यदा आगतः तदा सकारं त्वं मया सकारम असि नोदितः इति वाक्यस्य उपपत्तिः जाता शाब्दबोधः मदवृत्ति व्यापार जन्य सकार विषयिणी जिज्ञासा विषयकम जद ज्ञानम तच्च ज्ञानम त्वदवृत्तिः एवं भूता फल मुख्य विशेषका शाब्दबोधोपि नागेशमते संजातः भाष्यं च उपपन्नम इति नागेशनुक्तम इत्यादि उपपत्ति किंच इदानीं भवन्तः शेखरं पुनः अवलोकयन्तु बारं शेखरं पश्यन्तु शेखरकारः प्रमाणम् उपन्यस्यति इदानीं कथयति अतएव इत्यस्य अर्थः द्विकर्मकानां धातूनां समभिभ्याहारे द्विकर्मकानां धातूनां समभिभ्याहारे प्रधाने कर्मणि लकारः अक्ता प्रत्ययश्च आगच्छति अंगीकारादेव जे धातवः द्विकर्मकाः सन्ति गणे भ्वादितः आरभ्य चुरादिगणपर्यन्तं तत्तद्गणे बहवः धातवः द्विकर्मकाः सन्ति व्यापारद्वयार्थकाः सन्ति तर्हि व्यापारद्वयार्थकाः द्विकर्मकाः जे धातवः सन्ति तस्मिन् धातौ प्रधानीभूते कर्मणि लकारः प्रधानीभूते च कर्मणि अक्ता प्रत्ययः भवतीति अंगीकारादेव महाभाष्यकारः भगवान् पतंजलिः अकथितं च सूत्रे भाष्ये एकां कारिकाम् इदानीं वक्ति कथयति महाभाष्यकारः
प्रधान कर्मणि आख्ये लादीन्याहु दुकर्मणाम अप्रधाने दुहादीनाम इणन्ते कर्तुश्च कर्मणा। इयं कारिका वर्तते। इयं कारिका भवतां मनसि अनेकेषु ग्रन्थेषु अनेकेषु स्थलेषु बारं आगच्छति। सर्वप्रथमं कारिकायाः स्वरूपम् इदानीं भवन्तः सर्वे पश्यन्तु, तदनन्तरं कारिकायाः अर्थं गृह्णन्तु। नागेशः कारिकाम् उपस्थाप्य इदानीं प्रमाणत्वेन इमां कारिकाम् उपन्यस्यति, अर्थं च करोति। कथयति द्विकर्मणां प्रधान कर्मणि आख्ये लादीन आहुः द्विकर्मणां धातूनां योगे जे धातवः कर्मद्वययुक्ताः सन्ति तेषु धातुषु योगे प्रधान कर्मणि आख्ये प्रधान कर्मणि कर्मणः वाच्यत्वेन विवक्षिते प्रधान कर्मणि लकारः कर्तव्यः इति विवक्षिते लादीन आहुः। तत्र लकारः कर्तव्यः, प्रधान कर्मणः इदानीं विवक्षितत्वे प्रधान कर्म वाच्यः लकारः आगच्छेत् द्विकर्मक धातु विषये। अतः द्विकर्मक धातु विषये प्रधान कर्मणः वाच्यत्वेन विवक्षिते तत्र लादीन आहुः। तत्र लादयः लकारादयः कर्तव्याः इति कारिकायाः पूर्वार्धवाक्यस्य कारिकास्थस्य पूर्वार्धवाक्यस्य अयम् अर्थः। मन्येऽहं अत्र यन्त्रे बहवः आचार्याः इदानीं सन्नद्धाः कटिबद्धाः कृतसङ्कल्पाः सन्ति। सावधानाः आचार्याः विद्वांसः भवेयुः। पुनः उत्तरार्धवाक्ये उत्तरार्धस्थले नागेशः किं व्यवस्थापयति? सः कथयति अप्रधाने दुहादीनां वदतो व्याहतं वर्तते। भवन्तः अवलोकयन्तु, वदतो व्याहतं कथं? प्रथमं पूर्वार्धवाक्ये नागेशः कथयति प्रधाने कर्मणि लादीनाहुः, उत्तरार्धे कथयति अप्रधाने दुहादीनां। तर्हि अप्रधाने कथं दुहादीनां? दुहादयः अपि दुकर्मकाः, विभागानुकूल व्यापारानुकूल व्यापारार्थकाः। यदि विभागानुकूल व्यापारार्थकाः दुकर्मकाः तदा प्रधाने कर्मणि लादयः इदानीं भवन्ति। प्रधानच्च कर्मगामिति गौर्दुह्यते पयः। एतत् सर्वं यदि नागेशेन व्यवस्थापितं तदा किमर्थम् उत्तरार्धे कारिकायाः उत्तरार्धभागे किमर्थं कथयति अप्रधाने दुहादीनां? मन्येऽहम् इदानीं विष्णुकान्त पाण्डे महाभागा इदानीम् आगताः सन्ति। अस्माकम् अनुजाः अस्मद्गुरुचरणानां सन्निधौ सम्यक्तया व्याकरणम् एते अनुजाः अधीतवन्तः। ह्यः एकं किमपि विशिष्टं जिज्ञास्यम् अनुजैः तावदुपस्थापितम्। मन्येऽहं तस्य उत्तरं प्रथमतः आदौ व्याख्यानस्य आदौ एव अहं दत्तवान्। तदानीं तस्य नाम अत्र मया न दृष्टमासीत्। मन्येऽहं तैः श्रुतं। तपसा गुरुचरणानाम् आशीर्वचोभिः मन्मनसि यत्किमपि उत्तरं भगवता विश्वनाथेन दत्तं मह्यं तदुत्तरं मया निवेदितं। पुनश्च अनुजाय स्वस्ति इति अहं वच्मि, यतोहि इदानीं निरन्तरं ते अस्मिन् पटले सन्नद्धा भवन्ति। मन्येऽहं पारंपरिकशास्त्रविषये तेषां महती प्रीति सर्वेपि तादृशा एव सन्ति। न पक्षपातास्माभिः अनुष्ठीयते, प्रकृतम् अनुसरामि। इदानीं विष्णुकान्त महाभागाः जयपुरे ये आचार्याः सन्ति ते मम समक्षे इदानीं वर्तन्ते। अहं कथयामि, इदानीं सर्वेपि शृण्वन्तु। कारिका मया उक्ता प्रधान कर्मणि आख्ये लादीन्याहुः दुकर्मणाम् अप्रधाने दुहादीनाम् इणन्ते कर्तुश्च कर्मणा। इयं कारिका
नागेश भट्टेन अकथितं सूत्र प्रत्याख्यानावसरे कस्मिन् कर्मणि लकारः कर्तव्यः कर्मवाच्ये इति जिज्ञासायाम् इयं कारिका नागेशेन अत्र उपस्थापिता। तर्हि दुकर्मणां व्यापारद्वयार्थकानां गणे निर्दिष्टानां सर्वेषां दुकर्मणां धातूनां योगे यत् प्रधान कर्म भवति तस्य कर्मणः आख्ये वाच्यत्वेन विवक्षिते इदानीं प्रधाने कर्मणि लादीन आहु लकाराः कर्तव्याः। यथा गाम दोग्धिपयः इत्यत्र प्रधानीभूतं कर्म गाम व्यापारद्वयार्थकत्वपक्षे दुधातोः दुकर्मकत्वपक्षे यदि दुधातोः दुकर्मकत्वपक्षे प्रधाने कर्मणि लकारः आगच्छति तदा वदतो व्याहतम् अप्रधाने दुहादीनां कथमुच्यते इति उत्तरार्ध पूर्वार्धम यद वाक्यम तस्य वाक्यस्य उत्तरार्धेन वाक्येन सा विरोधा। उत्तरार्धे वाक्ये अप्रधाने दुहादीनाम उच्यते, पूर्वार्धे वाक्ये प्रधाने कर्मणि उच्यते। तर्हि दुकर्मकानां धातूनां योगे दु धातुः दुकर्मकः अकथितञ्च सूत्रपक्षेपि सूत्राभावे अयं धातुः दुकर्मकः विभागानुकूल व्यापारः दु धातुवर्थः विभागाश्रयस्य पैसः व्यापाराश्रयस्य गोः कर्मत्वं सिद्धं तदा दुकर्मक धातु योगे प्रधानं यत् कर्म गामिति तस्मिन् कर्मणि लकारः आगच्छति किन्तु कथम अप्रधाने दुहादीनाम् इति वदतो व्याहतम् इति विरुद्धस्य समागतस्य विरुद्धस्य च पूर्वार्धेन सह उत्तरार्धवाक्यस्य विरुद्धत्वम् एतत् सर्वं विरोधम् इदानीं परिहर्तुम अहम प्रयते। गुरुचरणैः अत्र अध्यापितमासीत् तैरुक्तम् अप्रधाने दुहादीनाम् इति उत्तरार्धं यद्वाक्यं तद्वाक्यम् अकथितञ्च सूत्र सत्वपक्षे। भवन्तः सर्वे शृण्वन्तु। अप्रधाने दुहादीनाम् इदं वाक्यम् अकथितञ्च सूत्र सत्वपक्षे प्रधान कर्मणि आख्ये लादीन आहु दुकर्मणाम् अकथितञ्च सूत्राभावे अतः न विरोधः। पक्षांतरम आश्रित्य उत्तरार्धम पक्षांतरम आश्रित्य पूर्वार्धम अतः पूर्वार्धस्य उत्तरार्धेन सह न कश्चित् विरोधः। मन्येऽहं सर्वैः इदानीम् अवगतम्। अप्रधाने दुहादीनाम् इदं वाक्यम् अकथितञ्च सूत्र सत्वपक्षे अकथितञ्च सूत्र पक्षे अप्रधाने कर्मणि लकारः आगच्छति अकथितञ्च सूत्राभावे प्रधाने कर्मणि लकारः आगच्छति अतः प्रधान कर्मणि आख्ये लादीन्याहुः दुकर्मणाम् इदं वाक्यम् अकथितञ्च सूत्राभावे वर्तते। अप्रधाने दुहादीनाम् अकथितञ्च सूत्र सत्वपक्षे वर्तते। अकथितञ्च सूत्रस्य सत्ता कदा स्थिति यदा दु धातोः एकव्यापारः अर्थः केवलं विभागानुकूल व्यापारः अयमेव दु धातोरर्थः तदा अप्रधानीभूतं कर्म गाम अकथितञ्च सूत्रेण कर्म संज्ञा तस्य भवति। अकथितञ्च सूत्रेण विहित यस्य कर्म संज्ञा विहिता तत् अप्रधानीभूतं कर्म भवति। अतः गाम दोग्धिपयः इति सूत्रेण इति वाक्ये अकथितञ्च सूत्रेण गाम इत्यस्य कर्म संज्ञा कर्तु सूत्रेण विभागानुकूल व्यापारार्थकत्वपक्षे न प्राप्ता। केवलं व्यापारजन्य फलाश्रयत्वेन विवक्षितस्य पैसः कर्म संज्ञा कर्तुः सूत्रेण प्राप्ता गो इत्यस्य कर्म संज्ञा न प्राप्ता। तदर्थम् अत्र अकथितञ्च सूत्रम् इदानीम् आरब्धव्यम्। अत्रापि महान् विवादः अग्रे आगच्छति। अग्रिमं सिद्धान्तम् इदानीं नैव अहम् उपस्थापयामि। यतो हि दीक्षितेन उक्तं यदि इदं सूत्रम् एकव्यापारार्थकत्वपक्षे इदं सूत्रं न स्यात् तदा मासाणां स्नेयात् इति षष्ठी स्यात्। यद् दीक्षितेन उक्तं तदा साधु नागेशः अग्रे तावत् कथयिष्यति। इदानीं अकथितञ्च सूत्रेण विहितं यत् कर्म तद् अप्रधानीभूतं कर्म। तर्हि अप्रधानीभूतं कर्म किं वर्तते गामिति सूत्रसत्वपक्षे अतएव उत्तरार्धे उक्तं कारिकायाम् अप्रधाने दुहादीनाम् इडन्ते कर्तुश्च कर्मणा। इडन्त प्रक्रियायां यः प्रयोज्यकर्ता तस्य प्रयोज्यस्य कर्तुः यदा कर्म संज्ञा भवति तस्मिन् कर्मणि लकारः आगच्छति। यथा मया पूर्वम् उक्तमासीत् देवदत्तः ग्रामं गच्छति यज्ञदत्तः प्रेरयति यज्ञदत्तः देवदत्तं ग्रामं गमयति
इत्यस्मिन् वाक्ये यज्ञदत्तः देवदत्तं ग्रामं गवेत् में प्रयोज्यः कर्ता यः देवदत्तः आसीत् तस्य इदानीं गतिबुद्धिसूत्रेण कर्म संज्ञा जाता तस्मिन् कर्मणि देवदत्त रूपे कर्मणि लकारः आगमिष्यति अतएव यणन्ति कर्तुश्च कर्मणः इति यणन्तस्थले स्थलस्य कृते यतो हि यणन्तस्थले सर्वेपि धातवः द्विकर्मकाः भवन्ति अकर्मकोऽपि धातु सकर्मको भवति यणन्तस्थले अतः सर्वेपि धातवः सकर्म कर्मयुक्ताः सकर्मकाः द्विकर्मकाः भवन्ति अकर्मकाः धातवः सकर्मकाः भवन्ति अतः अत्र अप्रधाने दुहादीनां यणन्ते कर्तुश्च कर्मणः इत्युक्त्वा एतत् सिद्धान्तम् उक्त्वा उत्तरार्धोपात्तातिरिक्ताः तर्हि उत्तरार्धोपात्ताः उत्तरार्ध वाक्ये अब उत्तरार्धम किम अप्रधाने दुहादीनामिति उत्तरार्धम नागेशा कीदृशं सिद्धान्तं प्रतिपादयति इत्युक्त्वा अप्रधाने दुहादीनां यणन्ते कर्तुश्च कर्मणः इति उक्त्वा उत्तरार्धोपात्तातिरिक्ताः के दुकर्मकाः इति नागेशः इदानीं कथयति प्रतिपादयति के द्विकर्मकाः उत्तरार्धोपात्तातिरिक्ताः तर्हि उत्तरार्धवाक्ये कः वर्तते दुहादिः तर्हि दुहादिः दुहादयः ये द्वादश धातवः सन्ति तदतिरिक्ताः के धातवः द्विकर्मकाः सन्ति इति नागेशः इदानीं पृच्छति उत्तरार्धोपात्तातिरिक्ताः के दुकर्मकाः इति प्रश्ने स्वयमेव नागेशः कथयति दुहाद्यतिरिक्ताः धातवः सन्ति नी बहि हरते नी धातु बह धातु ह्री धातु अयं धातुः सर्वथा तावद् व्यापारद्वयार्थकः अत्र एकव्यापारार्थकत्वम् अस्त्येव नहि इदमपि भवद्भिर्ज्ञेयं कथं द्वैरास्येन पाठः दुहादीनां द्वादशानां नीप्रभृतीनां चतुर्णाम् इति पृथक् पृथक् पाठः कथम् आगतः द्वैरास्येन कथं पाठः तर्हि अवश्यं साजात्यं नासीत् दुहादयः ये द्वादश धातवः सन्ति तैः साकं नीप्रभृतीनां धातूनां साजात्यं नासीत् वैजात्यम् आसीत् वैजात्यम आदाय एव द्वैरास्येन परिगणने द्वैरास्येन तावत् पाठः वर्तते भागद्वयेन पाठो वर्तते द्वादशादीनां दुहादीनाम् एकः चतुर्णां नीप्रभृतीनाम् अपरः न सम्भूय पाठः मिलित्वा पाठो नास्ति अन्यथा षोडश धातूनां सम्भूय संकलय्य परिगणने पाठः कर्तव्यः किमर्थं पृथक् पृथक् पाठः इति प्रश्ने स्वयमेव आचार्यः उत्तरयति अत्र द्वैरास्येन भागद्वयेन पाठस्य किं प्रयोजनम् इति निरूपण प्रसंगे कथयति नीप्रभृतयः चत्वारः धातवः सर्वदा व्यापारद्वयार्थकाः दुहादयः द्वादश धातवः सर्वदा व्यापारद्वयार्थकाः न सन्ति एकव्यापारार्थकत्वपक्षोऽपि एवञ्च व्यापारद्वयार्थकत्वपक्षः अपि वर्तते किंतु नीप्रभृतीनां धातूनां विषये एकव्यापारार्थकत्वपक्षः अस्त्येव नहीं केवलं व्यापारद्वयार्थकत्वपक्षेव अतएव द्वैरास्येन परिगणितवाक्ये पाठः अतएव इदानीं कथयति दुहादि अप्रधाने दुहादीनाम् इति उत्तरार्धवाक्ये उपात्ताः जे दुहादयः द्विकर्मकाः एतद् अतिरिक्ताः के धातवः द्विकर्मकाः इति प्रश्ने नागेशः कथयति नी बह हरतेः चापि गत्यर्थानां तथैव च गत्यर्थाः गतिबुद्धिप्रत्यवसानार्थे एतत् सूत्रेण विहिताः कर्मसंज्ञकाः यणन्ते ये धातवः तेऽपि द्विकर्मकाः दुहाद्यतिरिक्ताः नी बह ह्री धातवः दुहाद्यतिरिक्ताः द्विकर्मकाः अतः नी बह हरतेश्चापि गत्यर्थानां तथैव च द्विकर्मकेषु ग्रहणं द्रष्टव्यमिति निश्चयः दुहाद्यतिरिक्ताः एते धातवः द्विकर्मकेषु गृहीतव्याः इति निश्चयो वर्तते इत्युक्तं तत्र न्यादिग्रहणं नीबहरतेः इत्यत्र न्यादिग्रहणं यथा भवतां मते कृषि धातुः पठ्यते किमर्थं व्यापारद्वयार्थकस्य उपलक्षणत्वेन
कृषि धातु व्यापार द्वयार्थकानां धातूनां कृषि धातु उपलक्षणत्वेन गृहीतो वर्तते। तथैव यथा भवतां मते कृषि धातु उपलक्षणं व्यापारद्वयार्थकस्य तथैव मम मते न्यादिग्रहणमपि उपलक्षणम् अन्येषामपि धातूनां। केवलं न्यादिपदेन न्यादि नी अत्र नी बह हर इति धातुत्रयस्य पाठः नी धातु वा धातु ह्री धातु तर्हि अन्येपि धातवः द्विकर्मकाः तस्मादेव नागेशः कथयति यथा भवतां मते कृषि धातुः भवतां दुहादीनां मध्ये कृषि धातोः पाठः यथा कृषि धातुः द्विकर्मकस्य उपलक्षणं व्यापारद्वयार्थकस्य उपलक्षणं तथैव मन्मते नी बह हरते इत्यत्र न्यादिः द्विकर्मकानां धातूनाम् उपलक्षणं वर्तते इति। अतः एवं रीत्या दुहादयः धातवः व्यापारद्वयार्थकत्वपक्षे द्विकर्मकाः सिद्धाः। यदि द्विकर्मकाः सिद्धाः तदा व्यापारद्वयार्थकत्वपक्षे प्रधाने कर्मणि लकारः वक्तव्यः। प्रधानं च कर्म किं कर्तृप्रत्यय समभिप्रियाहारे प्रधानीभूतो यः व्यापारः तस्मिन् व्यापारे साक्षात् विशेषणीभूतं च यत्फलं तत्फलाश्रयत्वेन विवक्षितं यत्कर्म तत्कर्म प्रधानीभूतं कर्म। यथा गान्धोग्धिपयः इत्यत्र गोववृत्तिः यः व्यापारः सः प्रधानीभूतः व्यापारः तत्र शाब्दप्राधान्यं शाब्दबोधीय मुख्यविशेष्यत्व विशेष्यत्वरूपस्य प्राधान्यस्य सत्त्वात् तत्र प्रधानीभूते व्यापारे साक्षात् विशेषणीभूतं फलं गोवृत्ति व्यापारः तत्फलाश्रयत्वेन विवक्षितं कर्म गामिति तदेव कर्म प्रधानीभूतं कर्म तस्मिन् कर्मणि लकारः आगच्छति गौर्दुह्यते पया इति रूपं सिद्ध्यति। गौर्दुह्यते पयः इत्यस्मिन् वाक्ये एव अस्माकम् अनुजैः जिज्ञास्यमुपस्थापितं यत् कर्मणि प्रत्यये कृते कर्मवाच्ये तत्र प्रधानीभूतं कर्म किम्। गौर्दुह्यते पयः इत्यस्मिन् वाक्ये प्रधानीभूतं कर्म किम् मया प्रतिपादितं। यदि एकमेव कर्म यच्च प्रधानीभूतं कर्म तत्कर्म उक्तम् अन्यत् किमपि कर्म नास्ति जत् कर्म उक्तम तस्य प्रतीतिः अनुद्भूत कर्म शक्तिमत्वेन प्रतीतिः कर्मणः न उद्भूत कर्मत्व शक्तिमत्वेन प्रतीतिः अतएव प्रवृत्ति निमित्त तदाश्रयत्वेन प्रातिपदिकार्थत्वेन तस्य कर्मणः प्रतीतिः अतएव प्रथमा। तस्मात् एकमेव कर्म यदि पयः इति एकमेव कर्म तदा कस्य प्राधान्यं कस्य अप्राधान्यम् इति मन्येऽहं विचारस्य प्रसंगः नासीत्। अतएव केनापि आचार्येण कर्मवाच्यस्थले कर्मणः प्राधान्य विचारः नैव केनापि आचार्येण कृतः मन्येऽहम् इत्येव मया चिन्तितम्। अग्रे यत् किमपि भविष्यति तद् अहं प्रतिपादयिष्यामि। भवन्तः शृण्वन्तु। गाम्दोग्धिपयः इत्यस्मिन् वाक्ये निश्चितं जातं विभागानुकूल व्यापारानुकूल व्यापारार्थकः अयं धातुः द्विकर्मकः व्यापारद्वयार्थकाः द्विकर्मकाः द्विकर्मकेषु प्रधाने कर्मणि गाम् इत्यत्र लकारः सिद्धः। उभयोः कर्मणोः कर्तुरीप्सिततमं कर्मिति सूत्रेण कर्म संज्ञा सिद्धा जाता। अकथितं च सूत्रं न कर्तव्यम् अथ एव नागेशः कथयति एवं च इदं सूत्रं व्यर्थम्। यद्यपि इत्यतः आरभ्य एवं च इदं सूत्रं व्यर्थम् एतावत् पर्यन्तं नागेशेन प्रतिपादितं व्यापारद्वयार्थकत्वपक्षे प्रधानीभूते कर्मणि लकारे जाते सर्वं सिद्धम् इदं सूत्रं किमर्थं व्यर्थम् एतावत् पर्यन्तम् अस्माभिः विचारः उपस्थापितः। तथापि अग्रस्मिन् अन्यस्मिन् दिने पुनः स्वः तथापि शब्देन सूत्रस्य सार्थक्यं नागेशः प्रतिपादयिष्यति। एवंच दीक्षितेन मनोरमायां यदुक्तम् अकथितं च सूत्रम् एकव्यापारार्थकत्वपक्षे किमर्थं व्यर्थं न वा व्यर्थं तदा कथयति। यदि एकव्यापारार्थकत्वपक्षे आवश्यकं किन्तु यदि इदं सूत्रम् एकव्यापारार्थकत्वपक्षे न स्यात् तदा मासाणां स्नीयात् इतिवत् षष्ठी स्यात्। षष्ठी न स्यात् षष्ठी बाधनार्थम् इदं सूत्रम् अतएव गोसम्बन्धिपया इति बोधः। एतत् सर्वं यत् दीक्षितेन उक्तं तस्यापि खण्डनम् अग्रे भविष्यति। यतोहि अत्र षष्ठी प्राप्तैव नास्ति। दीक्षितेन यदुक्तं षष्ठी प्राप्ता तदा नागेशः प्रतिपादयिष्यति षष्ठी प्राप्ता
एतत् सर्वम अहम यथा परम भवतम अहम करिष्यामि विरमामि सर्वान् नमस्करोमि एवं सर्वेभ्यः विद्वद्भ्यः अहम धन्यवादं वितरामि कार्तज्ञं वितरामि अत्रैव अहम विरमामि धन्यवादार्हः।